योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते तेषाम् नित्याभियुक्तानाम् योगक्षेमम् वहाम्यहम्। सदाशिवसमारम्भाम् शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम शांतिः शांतिः शांतिः। परम श्रद्धेयाः परम पूज्याः प्रातस्मरणीयाः अस्माकं सर्वेषां समाराधकाः प्रथम ज्योतिर्लिंगाः भगवन्तः श्री सोमनाथ चरणाः, भगवन्तः पुराण पुरुषोत्तमाः, अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासंगिनः श्रवणभक्तिनिष्ठाः संस्कृत भाषानुरागिणः सद्ग्रन्थपरायणाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य परमया करुणया विभोर्वात्सल्येन च अद्य पुनरेकवारम् अस्माभिः आश्विनमासे कृष्णपक्षे द्वितीयायां सोमवासरे एतदनुसारम् अक्टोबर् मासस्य 30 दिनाङ्के त्रयोविंशति उत्तर 2000तमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं समेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणपूर्वकं वयं सद्ग्रन्थं सेवयामः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः श्रीमच्छङ्कराचार्याः विवेकचूडामणौ आत्मतत्त्वं किं ब्रह्मतत्त्वं किम् इति स्पष्टतया निवेदयन्ति, परिचयं च कारयन्ति, येन तत्र अस्माकं प्रवृत्तिः भवेत्। महापुरुषाः प्रायः तामेव प्रवृत्तिं कुर्वन्ति यां प्रवृत्तिं दृष्ट्वा अन्ये प्रेरिताः स्युः, एवं च तत्र तेषां कल्याणं भवेत्। अत्र भगवत्पादानामपि कश्चित् तादृशः सिद्धान्तः अस्ति इति कृत्वा एकस्य नृपस्य एकस्य खेटकस्य अर्थात् भटस्य वीरस्य उदाहरणं दत्त्वा उक्तं, राजा तावत्कालपर्यन्तमेव राजा अस्ति यावत्कालपर्यन्तं तस्य पार्श्वे राज्यमस्ति। एवं च वीरः सैनिकः अपि तावत्कालपर्यन्तमेव सैनिकः अस्ति यावत्कालपर्यन्तं तस्य समीपे तस्य पार्श्वे खेटकः अस्ति। तदस्माभिः ज्ञातम्। एतावुपाधि परजीवयोस्तयोः सम्यक् निरासेन परो न जीवः। राज्यं नरेन्द्रस्य भटस्य खेटकस्तयोरपोहेन भटो न राजा। अत्र शब्दः आसीत् अपोह। अपोह इत्यस्य अर्थः भवति यावत् दूरं न भवति तावत्, अभावः नास्ति तस्य तावत्। राज्यस्य अभावः नास्ति तावद् राजा अस्ति,
खेटकस्य अभावः नास्ति तावद् वीरः अस्ति भटः अस्ति। तद्वत् अस्माभिः अपि व्यतिरेकपद्धत्या एतस्मिन् जगति तादृश एव कश्चित् विलक्षणः व्यवहारः कर्तव्यः अस्ति येन व्यतिरेकपद्धत्या पूर्णब्रह्मणः परिचयः भवेत् यत् इदमपि ब्रह्म नास्ति इदमपि ब्रह्म नास्ति इदमपि नास्ति। एवं प्रकारेण तद् ज्ञातुं परमात्मनः एका माया अस्ति तस्याः आवरणमस्ति अहङ्कारः अस्ति तस्यापि एकम् आवरणमस्ति तावत् कालपर्यन्तं ज्ञानं न भवति। ज्ञानस्य बाधकतत्त्वं द्वयं वर्तते। एकं तत्त्वमस्ति परमात्मनः माया, द्वितीयं तत्त्वमस्ति अहङ्कारः। एतयोः द्वयोः निरासः भवति व्यतिरेकः भवति चेदेव ज्ञातुं शक्यते यत् किं ब्रह्मतत्त्वं, नान्यथा परिचयः न भवति। भगवद्गीतायामपि तत्र भगवता श्रीकृष्णेन उक्तं वर्तते, यदि भवन्तः मां प्राप्तुम् इच्छन्ति चेत् मायां तीर्त्वा आगच्छन्तु चेदेव ज्ञानं भविष्यति। मामेव ते प्रपद्यन्ते मायामेतां तरन्ति ते एव मां प्राप्नुवन्ति ये मायां तीर्त्वा आगच्छन्ति। अतः माया अपि एकं बाधकं तत्त्वमस्ति। यत् तत्त्वं परमात्मना एव निर्मितमस्ति, परमात्मनः एव रचना अस्ति। यावत् ईश्वरः न इच्छति तावत् कालपर्यन्तं मायायाः अपि निरासः न भवति, व्यतिरेकः न भवति, निवारणं न भवति, बाधकता न भवति, पश्चादेव साधकता भवति इति एकम्। द्वितीयमस्ति मनुष्ये परमात्मना एकः अहङ्कारः निहितः वर्तते। स च अहङ्कारः यदा नष्टः भवति, गलितः भवति, अहङ्कारः गलितः भवति चेदेव कस्यचित् विशेषतत्त्वस्य परिचयः भवति। तावत् कालपर्यन्तं विशिष्टतत्त्वं ज्ञातुम् अवसरः नास्ति। अस्माभिः शास्त्राणि यावन्ति शास्त्राणि श्रुतानि स्युः एकं मूल्यांकनं कर्तव्यम्। अस्माभिः स्वमूल्यांकनं कर्तव्यं वा शास्त्राणां यद् अध्ययनं कृतमस्ति तेषां शास्त्राणामपि एकवारं विहङ्गावलोकनं कृत्वा तद् द्रष्टव्यं भवति, तद् ज्ञेयं भवति, तत् चिन्तनीयं भवति। यत् केनचित् अहङ्कारी पुरुषेण परमतत्त्वस्य परिचयः प्राप्तः तादृशम् एकमपि उदाहरणं लभ्यते चेत् दीयताम्। एकमपि उदाहरणं तादृशं नास्ति। यत्र अहङ्कारः निर्मूलः भवति तत्रैव तस्य परिचयः भवति। यावत् कालपर्यन्तम् अहङ्कारः अस्ति तावत् कालपर्यन्तं ज्ञातुं न शक्यते इति कृत्वा अहङ्कारः बाधकः अस्ति। परमार्थस्य यः मार्गः अस्ति, परमपुरुषस्य यः मार्गः अस्ति, परमचैतन्यस्य यः मार्गः अस्ति, आत्मकल्याणस्य यः मार्गः अस्ति, तस्मिन् मार्गे यदि बाधकतत्त्वं किमपि अस्ति चेत् तद् बाधकतत्त्वम् अस्ति अहङ्कारः। इयं यथा प्रकृति इयं माया अपि परमात्मना काचिद् रचना अस्ति, तद् अहङ्कारः अपि परमात्मना एव प्रदत्तः वर्तते। श्रीमद्भगवद्गीतायाम् उक्तमस्ति भूमिरापो नलो वायु खं मनो बुद्धिरेव च अहङ्कार इति इयं मे भिन्ना प्रकृतिरष्टधा। इयं मम अष्टधा भिन्ना प्रकृतिः अस्ति इति परमात्मना एव उक्तं वर्तते। किन्तु शास्त्राणाम् अध्ययनं कृत्वा महापुरुषाणां सेवां कृत्वा एवं च निष्ठया यदि अस्माकं कश्चित् कुत्रचित् एकस्मिन् स्थाने पूर्णः समर्पित भावः अस्ति, काचित् शरणागतिः अस्ति, कश्चित् सेवाभावः अस्ति चेदेव अहङ्कारः निर्मूलः भवति, नान्यथा अहङ्कारः निर्मूलः न भवति। यावद् अहङ्कारः निर्मूलः न भवति तावत् कालपर्यन्तं परमचेतनस्य जिज्ञासा स्थिरा न भवति। परमतत्त्वस्य जिज्ञासा स्थिरा न भवति तावत् कालपर्यन्तम् आत्मकल्याणस्य मार्गः अस्माभिः न प्राप्तः एतदपि स्पष्टं ज्ञातुं च शक्यते। तर्हि माया इति ईश्वराधीना अस्ति। एवं च भगवता उपाधि पञ्चकोशैः वयं कदाचित् बाधकाः भवामः, अस्माकं यात्रा पञ्चकोशेषु एव स्थिरा भवति। अहङ्कारः कुत्रचित् उपाधिरूपः अस्ति इति कृत्वा तेन कारणेनापि अयम् एकः बाधः भवति। तर्हि अयं जीवः यद् ईश्वरीय तत्त्वं वर्तते तत् तत्त्वं ज्ञातुं न शक्नोति, तावत् कालपर्यन्तं ज्ञातुं न शक्नोति। तत्र ईश्वरः कारणभूतः अस्ति मायया, जीवः कारणभूतः अस्ति अहङ्कारेण पञ्चमहाकोशैः। अयं जीवः परमात्मानं परमतत्त्वं आत्मतत्त्वं ज्ञातुं न शक्नोति। अर्थात् एतस्य एकः एव सारः वर्तते यत्
अस्माभिः परमतत्त्वं परमचैतन्यं ज्ञेयमस्ति, तदर्थं काचित् यात्रा कर्तव्या अस्ति। सा यात्रा अहङ्कारं निर्मूलं कर्तुम् एवं च अंतःकरणं शुद्धं कर्तुं वर्तते। यदि एकवारम् अंतःकरणं शुद्धं भवति चेदपि शास्त्रेषु प्रवेशः भवति। यदि एकवारम् अस्माकम् अहङ्कारः नष्टः भवति चेदपि शास्त्रेषु प्रवेशः भवति वा शास्त्राणाम् अस्मासु प्रवेशः भवति। तर्हि अहङ्कारस्य नाशाय किम् उक्तं, कः उपायः? अहङ्कारस्तु सर्वेषु अस्ति। कुत्रचित् व्यक्तः भवति, कुत्रचित् अव्यक्तः भवति, कुत्रचित् लघुरूपेण भवति, कुत्रचित् गुरुरूपेण भवति, कुत्रचित् दीर्घरूपेण भवति। अहङ्कारः अस्ति। केचन जनाः कथयन्ति मयि अहङ्कारः नास्ति। एतदपि अहङ्कारस्यैव एकं रूपम् अस्ति। अस्माभिः न वक्तव्यं भवति यत् मयि अहङ्कारः नास्ति। अहङ्कारः अस्ति वा नास्ति इत्यस्य प्रमाणपत्रम् अन्यः कश्चित् जनः ददाति, तस्य निर्णयः अपि निष्ठापूर्वकं प्रामाणिकतया एव भवति। तत्रापि पक्षपातः न भवति यद् अहङ्कारः अस्ति वा न। किन्तु शास्त्रेषु एकः मार्गः दर्शितः अस्ति। यस्मिन् जने अधिकमात्रायां सेवाभावः अस्ति स सेवकः एव अहङ्काररहितः भविष्यति, अन्यस्य अवसरः नास्ति। अतः सेवा इति अहङ्कार निर्मूलनं कर्तुं कश्चिदेकः विशिष्टः उपायः अस्ति। शास्त्राणां सेवा, गवां सेवा, विप्राणां सेवा, यत्र यत्र अस्माभिः मन्दिरं गत्वा मन्दिरस्य सेवा, तीर्थानां सेवा, वृद्धानां सेवा, दरिद्राणां सेवा, रोगग्रस्तानां सेवा, एवं प्रकारेण अस्माभिः तत्र सेवा कर्तव्या भवति। सेवया अहङ्कारः नष्टः भवति इति उक्तं वर्तते। शास्त्रेषु अयम् एकः उपायः कश्चित् दर्शितः अस्ति। अतः उपाधिरूपेण एतानि बाधकतत्त्वानि मध्ये मध्ये आगच्छन्ति इति अनेन श्लोकेन अस्माभिः ज्ञातम्। तर्हि एतस्य व्यतिरेकः कया रीत्या कर्तव्यः? यत् बाधकतत्त्वम् अस्ति तस्य निवारणं कया रीत्या कर्तव्यं, निर्मूलनं कया रीत्या कर्तव्यं, निषेधः तस्य कया रीत्या कर्तव्यः? तर्हि भगवत्पादाः अग्रिमे श्लोके तस्य समाधानं यच्छन्ति। कया रीत्या एतद् भवितुम् अर्हति। अथात आदेश इति श्रुति स्वयं निषेधति ब्रह्मणि कल्पितं द्वयम् श्रुति प्रमाणानुगृहीत बोधात् तयोर्निरासः करणीय एव। तयोः निरासः करणीयः एव। अत्र एव इति भारपूर्वकम् उक्तं वर्तते भगवत्पादे। महापुरुषाः भावपूर्वकं वदन्ति, भारपूर्वकं न वदन्ति। यत् इदमित्थं कर्तव्यमेव अस्ति इति महापुरुषाः न कथयन्ति। यदि कुर्वन्ति चेत् वरम्, यदि भवति चेत् वरम्। किन्तु अत्र एव इति अव्ययपदं संस्थाप्य भारपूर्वकम् उक्तं यत् कया रीत्या एतस्य निषेधः भविष्यति। यत् बाधकतत्त्वम् अस्ति तस्य बाधकतत्त्वस्य निषेधः कर्तव्यः अस्ति चेत् कया रीत्या भवितुमर्हति? तर्हि अत्र श्लोकः दर्शितः। आदौ पदच्छेदः। अतः आदेशः इति श्रुतिः स्वयं निषेधति ब्रह्मणि कल्पितं द्वयं श्रुति प्रमाण अनुगृहीत बोधात् तयोः निरासः करणीयः एव। तयोः निरासः निषेधः करणीयः एव। इदानीम् अयम् आदेशः अस्ति। त्रयाणाम् आज्ञा बहु महत्वपूर्णा अस्ति। पश्चात् तासु तिसृषु आज्ञासु अस्माभिः विचारः कर्तव्यः न भवति। त्रयाणाम् आज्ञा महत्वपूर्णा वर्तते। केषां त्रयाणाम्? तर्हि प्रथमं वेदानाम् आज्ञा महत्वपूर्णा अस्ति, सा न उल्लङ्घनीया। यदि वेदः आदिशति, यदि अस्माभिः वेदस्य मार्गदर्शनं प्राप्तं, यदि वेदेन आदेशः प्रदत्तः, पश्चात् तत्र विचारः न करणीयः। द्वितीया आज्ञा महत्वपूर्णा अस्ति नृपस्य, राज्ञः, भूपालस्य, भूभृतः आज्ञा महत्वपूर्णा अस्ति। राजा, कश्चित् राजा आदिशति, पश्चात् तत्र ओम् इत्येव वक्तव्यं भवति। अस्तु, भविष्यति निश्चयेन। रामायणे यथा सुग्रीवः सर्वेभ्यः वानरेभ्यः आदेशं ददाति,
सर्वेपि वानराः एकेन रवेण स्वीकुर्वन्ति। ओम युद्धं भविष्यति, तत्र अस्माकं सहकारः भविष्यति। रामेण सार्धं रावणेन सह युद्धं कर्तुम् अस्माकं प्रवृत्तिः अस्तु इति मम आदेशः। सर्वेपि वानराः कथयन्ति हर हर महादेव, अर्थात् आदेशः अस्माभिः स्वीकृतः। ततः द्वितीया आज्ञा अस्ति राज्ञः नृपस्य। तृतीया महत्वपूर्ण आज्ञा वर्तते गुरोः। यदि गुरुः एकवारम् आदिशति चेत् लोट्लकारं यदि योजयति, लोट्लकारस्य उपयोगः प्रयोगं वा करोति गुरुः चेत् अस्माभिः तत्र विचारः न कर्तव्यः। यदि विधिलिङ्गेन कथयति चेत् तु कष्टं नास्ति, कर्तव्यमस्ति चेत् करोतु, अन्यथा चलिष्यति। किन्तु यदि एकवारं लोट्लकारेण प्रयोगः कृतः, आदेशः प्रदत्तः यत् त्वया इदमित्थं कर्तव्यमेवास्ति चेत् अस्माभिः तत्र विचारः न कर्तव्यः। आज्ञा गुरूणां यविचारणीया इति वाक्यम् आगच्छति रघुवंश महाकाव्ये। तर्हि गुरूणाम् आज्ञा अविचारणीया कर्तव्या, तत्र विचारः न कर्तव्यः। कारणं महापुरुषैः विचिन्त्य विचारपूर्वकम् एव आज्ञा प्रदत्ता अस्ति इति कृत्वा पश्चात् तस्याम् आज्ञायाम् अस्माकं विचारस्य आवश्यकता नास्ति। तर्हि अत्र भगवत्पादाः कथयन्ति इदानीम् आदेशः अस्ति मम, महापुरुषाः न आदिशन्ति, किन्तु अत्र भगवत्पादाः कथयन्ति। किन्तु सः आदेशः कस्य? भगवत्पादाः कथयन्ति मम न श्रुतेः। अत्र श्रुतिः नाम वेदः। वेदस्य आज्ञा अस्ति। द्विविधा पद्धति वर्तते, पूर्वम् अस्माभिः ज्ञातम्। अन्वय पद्धति अस्ति, व्यतिरेक पद्धति अस्ति। तर्हि व्यतिरेक पद्धत्यापि वेदेन आदेशः प्रदत्तः अस्ति। तस्य आदेशस्य अस्माभिः पूर्णतया परिपालनं कर्तव्यमिति अत्र भगवत्पादानां कथनम्। तर्हि इदानीं श्रुतेः आदेशः अस्ति। कः आदेशः अस्ति? यत् ब्रह्मभावः अस्ति तस्मिन् ब्रह्मभावे द्वैतभावः न कर्तव्यः। यद् ब्रह्मतत्त्वं द्विविधमस्ति इति न ज्ञेयम्। जीवः भिन्नः अस्ति, ब्रह्मतत्त्वं भिन्नमस्ति, एतादृशः द्वैतभावः न कर्तव्यः इति वेदवचनमस्ति। अतः वेदवचनस्य वेदाज्ञायाः पूर्णतया परिपालनं भवतु। अत्र कल्पितः भेदः अस्ति, किन्तु भेदः अस्माभिः न कर्तव्यः। वेदाः कथयन्ति, वेदप्रमाणम्। अत्र वेदाः कथयन्ति वा वेदः कथयति चेत् एकः वेदः कथयति इत्यस्यापि तात्पर्यं तदेव भवति यत् सर्वेपि वेदाः कथयन्ति इति कृत्वा वेदप्रमाणम्। यथा पुराणे एकं पात्रमस्ति सनत्कुमारः, तर्हि चत्वारः सनत्कुमाराः सन्ति। यदि एकः सनत्कुमारः वदति चेत् त्रयाणामपि तत्र अनुमोदनमस्ति इति स्वीकर्तव्यं भवति। सनत्, सनन्दन, सनातन, सनत्कुमारः इति चत्वारः कुमाराः सन्ति। तेषु एकः वदति, त्रयः शृण्वन्ति। पुनः कश्चित् एकः वदति, अन्ये त्रयः शृण्वन्ति। तर्हि एकेन सनत्कुमारेण उक्तं चेत् चतुर्णामपि सनत्कुमाराणां तदेव वचनं, तदेव कथनमस्ति। तद्वत् चतुर्षु वेदेषु केनचित् एकेन वेदेन काचित् आज्ञा प्रदत्ता चेत् सा आज्ञा चतुर्णामपि वेदानाम् अस्ति इति अस्माभिः स्वीकर्तव्यम्। पश्चात् तत्र विचारः अपि न कर्तव्यः, शङ्का अपि न कर्तव्या। श्रुतिप्रमाणम्। अतः श्रुतिः कथयति, कश्चित् एकः वेदः कथयति यद् ब्रह्मतत्त्वे द्वैतभावः न कर्तव्यः। अयं द्वैतभावः कल्पितः अस्ति, तस्य निषेधः न स्वीकृतः। वेदेन श्रुत्या द्वैतभावः न स्वीकृतः। कुत्र? ब्रह्मणि। अत्र श्रुतिप्रमाणम्। श्रुतेः आधारं गृहीत्वा अपरोक्षज्ञानेन एतस्य अध्यासस्य बाधः कर्तव्यः, निषेधः कर्तव्यः। अत्र द्वौ शब्दौ महत्वपूर्णौ स्तः। एकमस्ति अपरोक्षज्ञानम्। अपरोक्षज्ञानं नाम प्रत्यक्षज्ञानं। प्रत्यक्षज्ञानं नाम अनुभवपूर्णं ज्ञानम्, अनुभूतिपूर्णं ज्ञानं, निदिध्यासनम्। एकवारं यदि ज्ञानस्य अनुभवः भवति चेत् तेन अनुभवेन एवं च अध्यासः अर्थात् मिथ्या ज्ञानम्। अध्यासः अर्थात् मिथ्या ज्ञानम्। द्वैतभावः यः अस्ति सः अध्यासः अस्ति, मिथ्या ज्ञानम् अस्ति। तस्य निवारणं तदा एव भवति यदा अपरोक्ष ज्ञानं भवति, अर्थात् प्रत्यक्ष ज्ञानं भवति। यथा एकः दीपः प्रज्वलितः अस्ति,
स च दीपः यदि अस्माभिः पृष्टः स्पर्शः कृतः चेत् तत्र अग्निः अस्ति, तेजः अस्ति, दाहकतत्त्वम् अस्ति इति अस्माकम् अनुभवे आगच्छति। पश्चात् द्वितीयवारं तत् कर्तव्यं नास्ति। यदि एकवारं विवेकचूडामणेः पूर्णतया अभ्यासं कृत्वा काचित् एका विशिष्टा अनुभूतिः भवति चेत् ताम् अनुभूतिम् आश्रित्य एव अत्र निषेधः कर्तव्यः वर्तते। द्वैतभावस्य अनुभवाः विविधाः बहवः भवन्ति, अनुभूतिस्तु एका एव पर्याप्ता वर्तते। अनुभवानां संग्रहः कर्तव्यः वा बहवः अनुभवाः कर्तव्याः विविधेषु क्षेत्रेषु। यस्मिन् यस्मिन् क्षेत्रे वयं भवामः तस्य तस्य क्षेत्रस्य विविधाः अनुभवाः भवन्ति, विविधाः अनुभवाः भवन्ति। किन्तु अनुभूतिः यदि एका अपि अस्ति चेत् पूर्णा अस्ति, पर्याप्ता अस्ति। तासां संग्रहः न आवश्यकः। एका अनुभूतिः महत्वपूर्णा एका अनुभूतिः भवति चेत् अद्वैत भावस्य भवतु वा परमतत्त्वस्य परिचयाय भवतु वा आत्मतत्त्वस्य परिचयाय भवतु वा जगतः पूर्णपरिचयाय भवतु वा ईश्वरस्य परिचयाय भवतु वा मायां तीर्त्वा अग्रे गन्तुं काचित् विशिष्टा विलक्षणा अनुभूतिः भवतु, कापि एका अनुभूतिः अस्ति चेदपि पर्याप्ता अस्ति। अनुभवानां संग्रहः भिन्नः, किन्तु अनुभूति एका अपि श्रेष्ठा वर्तते। सहस्र अनुभवाः सन्ति, एवं च एका अनुभूतिः अस्ति चेत् अनुभूतेः क्षेत्रं श्रेष्ठमस्ति। अनुभवाः जगतः परिचयाय भवन्ति, अनुभूतिः परब्रह्मणः परिचयाय भवति। अनुभवैः किं भवति? जगतः ज्ञानं भवति। यत् जगत् कीदृशम् अस्ति, मम अनुभवः जातः, एते जनाः एतादृशाः सन्ति, मम परिवारे अयं जनः एतादृशः अस्ति, अत्र एतादृशम् अस्ति इति विविधाः अनुभवाः भवन्ति। पश्चात् वयं वदामः मया अयम् अनुभवः कृतः इति कृत्वा इदानीम् अहं तस्मिन् क्षेत्रे न गच्छामि, एतस्य परिचयः जातः इति कृत्वा अहम् एतादृशं न करोमि वा यत्किमपि अनुभव। उदाहरणार्थम् एतत् कथयामि। तर्हि अनुभवैः जगतः परिचयः भवति, अनुभूतेः वा अनुभूत्या परब्रह्मणः परमात्मनः परिचयः भवति। एतद् वचनं न विस्मर्तव्यम्। बहु महत्वपूर्णम् एकं वचनम् इदमस्ति यत् अनुभवानां संग्रहेण जगतः परिचयः, अनुभूतेः यदा संग्रहः भवति वा काचित् विशिष्टा अनुभूतिः भवति चेत् तस्य परिचयः भवति। अस्माभिः बहुधा उक्तम् एकोऽहं बहुस्यां प्रजाये सर्वं खल्विदं ब्रह्म अहं ब्रह्मास्मि तत्त्वमसि इति वचनानि बहुवारम् उक्तानि, किन्तु कदाचित् कस्यचित् वचनस्य एकवारमपि पूर्णतया अस्माभिः प्रतीतिः कृता, परिचयः प्राप्तः चेत् पर्याप्तम्। पश्चात् आवश्यकता नास्ति यत् इतः परं द्वितीयवारम् अनुभूतिः भवतु, तृतीयवारम् अनुभूतिः भवतु। श्रीमद् भागवत महापुराणे प्रथम स्कंदे देवर्षि नारदः स्वपूर्वचरित्रं श्रावयति व्यासाय, कथयति। व्यासं श्रावयति स्वपूर्वचरित्रं। तस्मिन् समये देवर्षि नारदः कथयति अहं 5 वर्षीयः बालः आसम्, किन्तु साधुपुरुषाणां सतां सेवया तेषाम् उच्छिष्टं भोजनं भुक्त्वा मया एकस्मिन् समये तादृशी काचित् विशिष्टा अनुभूतिः कृता यद् एकस्मिन् वृक्षे स्थित्वा, वृक्षस्य अधोभागे स्थित्वा मया काचित् ध्यानावस्था सम्प्राप्ता। तस्मिन् समये परमात्मनः एकं स्वरूपं दृष्टं, तत् स्वरूपं सत्यमस्ति वा असत्यमिति ज्ञातुं मया नेत्रे उद्घाट्य अवलोकितं चेत् तत् स्वरूपं मम नेत्रयोः पुरस्तात् नासीत्, किन्तु एकवारं मया तत् स्वरूपम् अवलोकितं। तस्मिन् समये परमात्मा कथयति इदं ममेव स्वरूपम् आसीत्, किन्तु एतस्मिन् जन्मनि एकवारमेव इयम् अनुभूतिः भविष्यति, इतः परं तव यावान् पुरुषार्थः भविष्यति तथापि द्वितीयवारम् इयम् अनुभूतिः न भविष्यति, किन्तु एतस्याः अनुभूतेः स्मरणम् अग्रिमजन्मनि अपि भविष्यति, तेनाधारेण तव अग्रिमा यात्रा भविष्यति। अतः अनुभूतेः उदाहरणानि शास्त्रेषु प्रदत्तानि सन्ति। कथनस्य बीजम् एतदस्ति, कथनस्य तात्पर्यम् एतदस्ति यद् अनुभूतिः एका अस्ति चेदपि पर्याप्ता अस्ति, कुत्रचित् एकस्मिन् स्थाने अस्ति चेदपि पर्याप्ता अस्ति, कुत्रचित् अस्माभिः अद्वैत भावः अनुभूतः अस्ति चेदपि पर्याप्तः अस्ति। सर्वत्र अस्माभिः अद्वैत भावेन व्यवहारः
न क्रियते वा कर्तुं न शक्यते, किन्तु कुत्रचित् अद्वैत भावेन अस्माभिः एतद् ज्ञातम् अस्ति, कुत्रचित् अध्यासस्य अर्थात् मिथ्या ज्ञानस्य लोपः जातः चेत् पर्याप्तमिदम्। तद्वत् अत्र भगवत्पादाः कथयन्ति यत् अध्यासस्य बाधा कर्तव्या, अर्थात् मिथ्या ज्ञानं नष्टं भवेत् तदर्थं यात्रा कर्तव्या। मनुष्याणां स्वभावः कीदृशः? अहं ज्ञानं प्राप्तुं यत्नशीलः अस्मि, प्रयत्नं करोमि, ज्ञानाय प्रयत्नं करोमि, ज्ञानाय प्रयत्नं करोमि। ज्ञानाय प्रयत्नः न कर्तव्यः अस्ति, अज्ञान निवारणाय प्रयत्नः कर्तव्यः। ज्ञानं तु आदौ एव सर्वं निहितम् अस्ति, अस्मासु तत्सर्वं सकलं ज्ञानम् अस्ति। यज्ञानं वेदे वर्तते, यज्ञानं पुराणे वर्तते, यज्ञानं शास्त्रे अस्ति, तत् निखिलं ज्ञानं सकलं ज्ञानम् अस्मासु निहितं वर्तते। अतः ज्ञानस्य परिचयः कर्तव्यः अस्ति, तत्पूर्वम् अज्ञानस्य निवारणं कर्तव्यमस्ति। यद् इदानीम् एतद् अज्ञानमपि नश्यतु, एतद् अज्ञानमपि नष्टं भवतु, एतस्य अज्ञानस्य परिहारः कर्तव्यः, निषेधः कर्तव्यः, व्यतिरेकः कर्तव्यः। एवं प्रकारेण उक्तं वर्तते। यदि अध्यासः भवति, मिथ्या ज्ञानस्य निवारणं भवति, बाधः भवति चेत् अस्माकं नेत्रयोः पुरस्तात् यः व्यावहारिकः समाजः यः अस्ति, सः समाजः यत्किमपि व्यवहरति तत्सर्वं मिथ्या ज्ञानमस्ति इति अस्माभिः स्वीकर्तव्यम्। मिथ्या ज्ञानस्य इयं लघ्वी व्याख्या वर्तते। जगति जनानां यः व्यवहारः अस्ति सः व्यवहारः मिथ्या ज्ञानम् अस्ति। मिथ्या ज्ञानम् अर्थात् किमपि न, लौकिकः व्यवहारः। यत्र यत्र लौकिकता अस्ति तत्र तत्र मिथ्या ज्ञानम् अस्ति। अतः तद् मिथ्या ज्ञानस्य निवारणं यथाशक्यं झटिति अस्माभिः कर्तव्यं, प्राप्तव्यम् अस्ति इति कृत्वा शास्त्राणाम् आश्रयं कृत्वा, महापुरुषाणाम् आश्रयं कृत्वा तद्ज्ञानम् अस्माभिः अनुभूयते। कारणं तत्र मिथ्या ज्ञानं नास्ति, अध्यासः नास्ति। महापुरुषाणां व्यवहारः कदापि कृत्रिमः न भवति, लौकिकः न भवति, औपचारिकपद्धत्या न भवति। अतः तन्निवारणं भवति। एतस्य अस्माभिः अनुसन्धानं कर्तव्यम्। महापुरुषाः सहजावस्थायां जीवन्ति इति कृत्वा तेषां जीवनस्य प्रभावः अस्माकम् उपरि पतति। कारणं तत्र मिथ्या ज्ञानं नास्ति, भ्रान्तिः नास्ति, अध्यासः नास्ति, यथार्थरूपेण जीवन्ति, यदस्ति तत् कथयन्ति, यद् अनुभूतमस्ति तत् कथयन्ति इति कृत्वा तेषां वचनानां प्रभावः। एवं च जगति बहवः जनाः सन्ति, ते ब्रह्मतत्त्वस्य चर्चामपि न कुर्वन्ति, ते यत्किमपि वदन्ति तत्र अस्माकं विश्वासः अपि न भवति। कारणं तेषां वचनेषु सात्विकता नास्ति, अनुभूतिः नास्ति, अध्यासः अस्ति, मिथ्या ज्ञानम् अस्ति इति वयं जानीमः। इति कृत्वा तत्र अधिकतया अस्माकं प्रवृत्तिः न भवति। महापुरुषाणां जीवनं, साधूनां जीवनं, सतां पुरुष जीवनं, गुरूणां जीवनं, एतेषां सर्वेषां महानुभावानां जीवनं विलोक्य अस्माकम् अयम् एकः निष्कर्षः वर्तते। कश्चित् समर्थः पुरुषः वदति, कश्चित् सद्गुरुः वदति चेदस्माकं तत्र श्रद्धा भवति। तदेव वाक्यं समाजे कश्चित् लौकिकः जनः वदति चेत् तत्र अस्माकं श्रद्धा न भवति। कारणं तद् वाक्यं तस्य आचरणे नास्ति, तस्य व्यवहारे नास्ति, तत्र अध्यासः अस्ति, तत्र मिथ्या ज्ञानम् अस्ति, सः उपरिष्टाद् वदति। एवं च महापुरुषः अनुभूतिपूर्णं तद्वचनं विस्तारयति इति कृत्वा अस्माभिः तत्र विश्वासः कर्तव्यः। महापुरुषाणां वचनेषु विश्वासः भवति, तत्र अनुभूतिः अस्ति, तत्र श्रद्धा अस्ति, तत्र मिथ्या ज्ञानं नास्ति इति कृत्वा श्रुतिः तत्र जीवति। महापुरुषाः यथा जीवन्ति तत्र श्रुतिः जीवति, तत्र वेदाः शास्त्राणि जीवन्ति इति कृत्वा अस्माभिः उच्यते यत् श्रुतिर्विभिन्ना स्मृतयोऽपि भिन्ना, नैको मुनिर्यस्य वचः प्रमाणं, धर्मस्य तत्त्वं निहितं गुहायां, महाजनो येन गतस्य पंथाः। महापुरुषाः येन मार्गेण गच्छन्ति तेन मार्गेण वयमपि गच्छामः। येनास्य पितरो याता, येन याता पितामहः। तर्हि एवं प्रकारेण अस्माभिः एतदपि स्वीकर्तव्यं वर्तते यत् अत्र निषेधः कर्तव्यः अस्ति मिथ्या ज्ञानस्य, अध्यासस्य। यदा अध्यासः नष्टः भवति, मिथ्या ज्ञानं नष्टं भवति चेत् ज्ञानम् अस्त्येव। एकः मेघः मध्ये आगतः अस्ति, नान्यथा सूर्यः अस्ति एव। सूर्यस्य उपरि मेघस्य एकम् आवरणम् आगतं, तेन आवरणेन
अस्माभिः विचार्यते यद् अन्धकारः अस्ति, किन्तु कश्चित् वायुः आगच्छति, मेघः गच्छति चेत् सूर्यः तत्रैव अस्ति, तद्वत् ज्ञानं तत्रैव प्रकाशितम् अस्ति। अस्माकं चेतसि अपि ज्ञानस्य सूर्यः अस्त्येव, किन्तु मायायाः एकः कश्चित् मेघः आगतः, अध्यासस्य कश्चित् एकः मेघः आगतः, तेन कारणेन तद् ज्ञानम् आच्छादितम् अस्ति। नान्यथा ज्ञानं तत्रैव अस्ति, सुनिश्चितमस्ति, प्रकाशितमस्ति, स्वयं प्रकाशितमस्ति, तन्निवारणेन तत् प्रकटितं भवति। अस्माभिः अनुभूयते, ओ मया ज्ञानस्य आवरणं प्राप्तं, केनचित् महापुरुषेण मयि ज्ञानं रोपितं। तद् रोपितं ज्ञानं नास्ति, परमात्मना यद् आरोपितं ज्ञानम् अस्ति तस्यैव ज्ञानस्य परिचयः सः महापुरुषः कारयति। भगवत्पादाः तदेव कुर्वन्ति। अत्र एतैः श्लोकैः किं भवति, अस्माकं सुप्तं यद् ज्ञानमस्ति तद् ज्ञानं जागृतं भवेत्, मायायाः यद् आवरणम् अस्ति तद् दूरं भवेत्, अध्यासः यः अस्ति अर्थात् मिथ्या ज्ञानं यदस्ति तद् नष्टं भवेत्। जागतिकः शब्दः ध्यानेन श्रोतव्यः, सावधानेन श्रोतव्यः। जागतिकः, जागतिकः नाम जगतः अयं व्यवहारः जागतिकः। तादृशः कश्चित् व्यवहारः अस्ति, स च व्यवहारः अस्माभिः न द्रष्टव्यः। जगत् किं करोति, जनाः किं वदन्ति, जनाः किं व्यवहरन्ति, जनाः किं कथयन्ति, तत्र अस्माकं यदि दृष्टिः नास्ति चेदेव झटिति मिथ्या ज्ञानं नष्टं भविष्यति। किन्तु तदर्थं कश्चित् एकः परिचयः आवश्यकः जगतः। यैः महापुरुषैः जगतः परिचयः प्राप्तः, पश्चादेव जागतिकः व्यवहारः त्यक्तः। तत्र बुद्धः अपि आगच्छति, तत्र महावीरः अपि आगच्छति, तत्र मन्थरायाः वा कैकेय्याः वचनं श्रुत्वा रामः गच्छति चेत् जगतः एकः कश्चित् विलक्षणः व्यवहारः ज्ञातः। सीता अपि, तत्र बहूनि उदाहरणानि सन्ति अस्माकं शास्त्रेषु। जगतः व्यवहारः अस्ति जागतिकः, अतः तस्य व्यवहारस्य यदि एकवारं पूर्णपरिचयः भवति, पश्चात् तत्र अस्माकं प्रीतिः न भवति, तत्र अस्माकं प्रवृत्तिः न भवति। कारणं वयं जानीमः एतेषां वचनानि तु समये समये परिवर्तितानि भवन्ति, अत्र विश्वासः न कर्तव्यः। वेदाः अनादिकालात् सन्ति, किन्तु तेषु वचनेषु परिवर्तनं नास्ति। यस्मिन् समये उक्तं यदुक्तं तस्मिन् समये यदुक्तं तदस्मिन् समये अपि तदैव अस्ति, तत्र परिवर्तनं नास्ति। जागतिकः यः व्यवहारः अस्ति तत्र समये समये परिवर्तनम् आगच्छति। इदानीम् एतादृशं कर्तव्यमस्ति, इदानीम् एतत् मम द्वितीयं सोपानम् अस्ति, इदानीम् एतादृशं करोतु। अस्माभिः एकं कार्यं क्रियते येन शान्तिः भवेत्, द्वितीयं कार्यं क्रियते कदाचित् तेन पूर्णतया शान्तिः भवेत्, किन्तु जगतः व्यवहारः परिवर्तनशीलः भवति, अतः तस्य सन्तोषः नास्ति, एवं च एकं सातत्यं नास्ति। किन्तु वेदः सत्युगे यदुक्तवान् तद् इदानीमपि तदेव वदति। तत्र वचनपरिवर्तनता नास्ति, वचने भिन्नता नास्ति। यदुक्तं सत्यं वद चेत् सत्यं वद, इदानीमपि। इदानीं तथा न उक्तं सत्यं वक्तव्यमस्ति चेत् वद, नान्यथा चलिष्यति इति वेदवचनं नास्ति। धर्मं चर, मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव, अतिथिदेवो भव, यान्यस्माकं सुचरितानि तानि त्वया सेवितव्यानि नो इतराणि इति वेदवचनं, श्रुतिवचनम् अस्ति। तत्र परिवर्तनं नास्ति। इदमित्थम् उक्तमस्ति चेत् तथैव भवति, तदेव भवति। किन्तु जागतिकः व्यवहारः कदाचित् एतादृशं वदति, कदाचित् एतादृशं वदति। एतस्य व्यवहारस्य सातत्यं नास्ति, अतः तस्य निषेधः कर्तव्यः। तद् मिथ्या ज्ञानम् अस्ति। कः जनः कस्मिन् समये किमर्थं किं वदति इति न जानाति। शास्त्रं लक्ष्यीकृत्य कश्चित् वदति चेत् तत्र विश्वासः कर्तव्यः। संसारं लक्ष्यीकृत्य वदति चेत् तत्र विश्वासः न कर्तव्यः। कारणं संसारः परिवर्तनशीलः, शास्त्राणि अपरिवर्तनशीलानि। शास्त्रेषु परिवर्तनं नास्ति, संसारे परिवर्तनम् अस्ति। अतः यत्र परिवर्तनम् अस्ति तस्य विश्वासः न कर्तव्यः, तत्र अधिका यात्रा न कर्तव्या, तत्र अधिकं न स्थेयं, तस्य विचारः अधिकः मास्तु। किन्तु शास्त्रं कथयति, वेदः कथयति चेदस्माभिः तत् स्वीकर्तव्यं। मतयो यत्र गच्छन्ति तत्र गच्छन्ति वा नराः, शास्त्राणि यत्र गच्छन्ति तत्र गच्छन्ति ते नराः। संसारः यत्र गच्छति तत्र न गन्तव्यं, शास्त्रं यत्र गच्छति तत्र गन्तव्यम्। अतः अत्र भगवत्पादाः वेदस्य प्रमाणं दत्त्वा कथयन्ति, अयम् आदेशः अस्ति, एतस्य परिपालनं कर्तव्यं। तर्हि कः आदेशः?
अद्य चर्चायाः तात्पर्यं किम्? तर्हि अद्य चर्चायाः तात्पर्यमस्ति यत् अध्यासस्य बाधः कर्तव्यः, अर्थात् मिथ्याज्ञानं नष्टं भवेत्, तदर्थं प्रयत्नः एकम्। एवं च द्वितीयं, कल्पितद्वैतभावः अस्ति, सः कल्पितः एव अस्ति, वास्तविकरूपेण द्वैतभावः नास्ति, इयमपि वेदानाम् आज्ञा अस्ति इति अस्माभिः स्वीकर्तव्यम्। अर्थात् अद्वैतभावेन जीवनं यापनीयम्। पूर्वम् अस्माभिः उक्तमस्ति यत् भगवत्पादैः कुत्रापि अहम् अद्वैतवादस्य पुरस्कर्ता अस्मि, अद्वैतवादः मया स्थापितः अस्ति, मम वादः अद्वैतवादः अस्ति इति भगवत्पादैः न कदापि कुत्रापि उक्तम्। किन्तु तेषां वचनेषु, तेषां सिद्धान्तेषु, तेषां श्लोकेषु कदाचित् कदाचित् तादृशः अवसरः आगच्छति येन अवसरेण, येन ज्ञानेन, येन श्लोकेन, येन सिद्धान्तेन ज्ञातुं शक्यते यत् भगवत्पादानाम् अयम् अद्वैतवादः अस्ति वा अद्वैतवादे भगवत्पादाः विश्वसिति। अद्वैतवादे भगवत्पादः विश्वसिति इति अस्माभिः तत्र विश्वासः कर्तव्यः। तद्वचनं तदा सिद्धं भवति, तत्पूर्णं भवति इति अत्र उक्तं वर्तते। अतः एतस्य बृहदारण्यकोपनिषदः उदाहरणं दत्वा उक्तं वर्तते। अन्याः अपि उपनिषदः सन्ति, किन्तु बृहदारण्यकोपनिषदि अपि एतत् प्रमाणं वर्तते। सर्वासु उपनिषत्सु ऋषिवचनानि सन्ति, उपनिषदः अपि श्रुतयः एव सन्ति, अर्थात् वेदवचनानि एव सन्ति इति उक्तं वर्तते। अतः नेति नेति इति कुत्र आगच्छति? गुर्जर भाषायां तो अस्माभिः एकस्मिन् भजने तत् श्रूयते, नेति नेति ज्યાં वेद कहे छे मारू चितडું ત્યાં जावा चाहे छे इति भजनम् अस्माभिः श्रुतं वर्तते। किन्तु अयं नेति नेति इति शब्दः वेदवचनमस्ति, कुत्र अस्ति? बृहदारण्यकोपनिषदि अस्ति। अतः निषेधं कृत्वा व्यतिरेकपद्धत्या अन्ततो गत्वा अद्वैतभावे अस्माकं स्थिरता भवतु, तदर्थं श्रुतिः कथयति इति भगवत्पादाः कथयन्ति। श्रुतिः कथयति इति भगवत्पादाः कथयन्ति। नेति नेति इति कथयति, अर्थात् व्यतिरेकपद्धत्या अस्माभिः इदं ज्ञेयमस्ति इति अत्र कथनस्य तात्पर्यं वर्तते। अर्थात् आदेश इति श्रुतिः स्वयं श्रुतिः आदिशति वा आदेशं करोति। निषेधति ब्रह्मणि कल्पितं द्वयम्। अत्र द्वैतभावः अस्ति, सः द्वैतभावः कल्पितः अस्ति। कुत्र द्वैतभावः कल्पितः अस्ति? ब्रह्मणि। अत्र ब्रह्म शब्दस्य सप्तमी एकवचनम् अस्ति। ब्रह्मणि द्वैतभावः कल्पितः अस्ति, वास्तविकः नास्ति। श्रुति प्रमाणानुगृहीत बोधात् तयोर्निरासः करणीय एव इति अत्र कथनस्य तात्पर्यं वर्तते। कालः सञ्जातः इति कृत्वा द्वाभ्यां श्लोकाभ्याम् अयं जनः अत्रैव विरमति। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।